कृष्णाय वासुदेवाय प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जन्माद्यस्य यतोऽन्वयात् इतरस्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्म हृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्यकृतिभिः शुश्रूषुभिक्षणात् निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। त्रिविक्रमः वदति कः श्लोकः? पद्मावती वदतु। अथ चतुर्थोऽध्यायः। वैयासकेः इति वचस्तत्त्वनिश्चयम् आत्मनः उपधार्य मतिं कृष्णे औत्तरेयः सतीं व्यधात्। संक्षेपतः श्रुत हरिचरितत्वात् तस्मिन्नेव आहित अंतःकरणस्य परीक्षितः भक्त्यतिशयात् पुनः विशेषतः श्रोतकामस्य हरिसज्जन लीला विलास विषय प्रश्न प्रकारः। श्री शुकाचार्यस्य गुरुदेवता नमस्कार पुरस्सरं तत्प्रश्न प्रतिवचन प्रतिज्ञा प्रकारश्च इदानीम् अस्मिन् अध्याये निरूप्यते। तत्र प्रथमतः शुकोपदेशात् तस्य प्रवृत्त विज्ञान विरक्ति अनुवदति। वैयासकेः इति वचः तत्त्वनिश्चयम् आत्मनः तत्त्वनिश्चयम् आत्मनः सकलगुणपरिपूर्णस्य इत्यर्थः। सर्वगुणपरिपूर्णस्य हरेः तत्त्वनिश्चयम् तत्त्वस्य निश्चयः येन भवति तत् तत्त्वनिश्चयम्। तत् हरेः तत्त्वनिश्चयम् उपधार्य अर्थात् हृदि निधाय सतीं मतिं भक्ति परिप्लुतां तदेव उच्यते। मतिं कृष्णे सतीं मतिं कृष्णे औत्तरेयः व्यदात्। सतीं मतिम् इत्यस्य अर्थः कः? सद्बुद्धिम् इत्यर्थः। अर्थात् भक्ति परिप्लुतां मतिम् औत्तरेयः अयं परीक्षिते कृष्णे व्यधात् श्रीकृष्णे निक्षिप्तवान्। अर्थात् परीक्षिते मनसि श्रीकृष्णम् एव चिन्तितवान्। आत्मजाया सुतागार वशुद्रविणबन्धुषु राज्ये च अविकले नित्यनिरूढां ममतां जहौ। प्रथमतः किं करणीयम् इति अत्र अयम् अस्माकं प्रति सूचयति। यद्यस्माकं मुक्तिरावश्यकी भवति तर्हि किं करणीयम्? प्रथमतः वैराग्यम् आवश्यकं भवति। विरागः सर्वसङ्गपरित्यागः प्रथमतः तदेव भवेत् इति उच्यते। अतः एव सः वदति आत्मजाया राज्यादिचिन्ता मल कलिल अंतःकरणस्य तस्य कृष्णे सन्मतिविधानं कथम्? यदि अस्माकं मनः पत्नी पुत्रादिषु अस्माकं गृहवाहनादिषु यदि अस्माकं मनः सक्तं भवति चेत्
श्रीकृष्णे कथं वा मतिं दातुं शक्यते कृष्णे वा केवलं कृष्णे कथं वा मतिं निदध्यात् तत्र श्रीकृष्णे एव मतिं निधातुं नैव शक्यते Этот, как макарончики попробуем. तत्र अतः तदुक्तं सः औत्तरीयः सः आत्मजायादौ अन्येषां नित्यनिरूढां ममतां जहौ इत्यन्वयः अन्येषाम् आत्मजायादौ नित्यनिरूढां ममतां तां ममताम् इदानीम् अयं जहौ प्रथमतः तत्र संगं त्यक्तवान् अभिमानं त्यक्तवान् इत्युच्यते हरेः सर्वस्वातन्त्र्यादिज्ञानविदुराणां सर्वस्वातन्त्र्यं कुत्र वर्तते भगवति वर्तते यदि इदं ज्ञानं निरूढं भवति तर्हि अस्माकम् अन्यत् सर्वं ज्ञायते अतः तदेव उच्यते सर्वस्वातन्त्र्यादि हरेः एव सर्वस्वातन्त्र्यं वर्तते इति ज्ञानविदुराणां ज्ञानरहितानां जनानाम् अहं मम इति नित्यनिरूढां नित्यं तद्विदुषा पुरैव त्यक्ताम् अपि तदा विशेषतः त्यक्तवान् एवञ्च अन्यैः तज्ज्ञानं न भवति अन्यैः अन्येषां पुनः नित्यनिरूढा वर्तते मतिः पत्नी जाया आगारादौ परन्तु अयं सर्वं त्यक्तवान् इदानीं त्यक्तवान् वा परीक्षित् इति चेत् पुरैव त्यक्ताम् अपि तां तदा विशेषतः पुनः त्यक्तवान् इत्यर्थसूचनाय अत्र च शब्दः वर्तते आत्मजाया सुतागार पशुद्रविणबन्धुषु राज्ये च अविकले राज्ये नित्यनिरूढां च तदेव उक्तं ममतां जहौ च पुनः विशेषरूपेण त्यक्तवान् इत्यर्थः अत्र आत्मा नाम अत्र आत्मनः विषये कथं वा वैराग्यम् इति चेत् आत्मा नाम जीवः इति नार्थः अत्र आत्मशब्दस्य देहः इत्यर्थः स्वाम्यमात्यो पुरं राष्ट्रं कोशदण्डौ तथा सुहृत् सप्तैतानि समस्तानि लोकेऽस्मिन् राज्यमुच्यते इति मनुवचनात् अविकले सप्त अर्थात् सप्त प्रकृतिपूर्णे राज्ये इत्यर्थः विकलतां न गतं राज्यम् अविकले राज्ये इति उक्तं राज्यं नाम किं मनुः किं वदति एकं राज्यं वर्तते राज्यं नाम किं भवति इति चेत् तत्र कश्चन स्वामी भवेत् अमात्यः भवेत् पुरं राष्ट्रं कोशः दण्डः सुहृत् एतत् सर्वं यत्र भवन्ति यत्र वर्तन्ते तद् राज्यं भवति सप्तैतानि समस्तानि लोकेऽस्मिन् राज्यमुच्यते इति मनुवचनात् एतादृश अविकले राज्ये नित्यनिरूढां ममतां जहौ यतः यदा सः अत्यन्तं बालकः आसीत् तदानीमेव राज्यसम्बन्धं सः प्राप्तवान् अतः नित्यनिरूढां ममतां सः इदानीं विशेषरूपेण जहौ इति उच्यते पप्रच्छ पप्रच्छ च इममेवार्थं यन्मां पृच्छत सत्तमाः कृष्णानुभावश्रवणे
श्रद्धदानो महायशाः तदेव उच्यते। पप्रच्छ च इममेव अर्थं यन्मां पृच्छत सत्तमाः। इदानीम् अत्र सूतपुराणिकः शौनकादिं प्रति एवं वदति, किमन्यत् पृष्टवान् अयं राजा इति प्रश्नं परिहरति। पप्रच्छ च इममेव अर्थं यन्मां पृच्छत सत्तमाः कृष्णानुभावश्रवणे श्रद्धदानो महायसाः। कृष्णस्य अनुभावः कृष्णानुभावश्रवणे किमन्यत् पृष्टवान् पप्रच्छ तदेव उच्यते। कृष्णविषयक कथायाः श्रवणे श्रद्धदानः महायशाः। कः? अयमेव परीक्षते। अत्यन्तं श्रद्धा वर्तते, अतः श्रद्धां निक्षिप्तवान्। काम्यकर्म परित्यागेन हरिरेव स्वामी मम इति दृढविश्वासेन भगवतः महिमानं श्रोतुम् अत्यन्तं श्रद्धा वर्तते। तादृशश्रद्धां सः प्रदर्शयामास। भवद्भिः यो विषयः पृष्टः तमेव विषयं सोपि परीक्षित सः राजा सोपि शुकं प्रति पप्रच्छ इति सूतपुराणिकः शौनकादीन् प्रति उवाच। संस्थां विघ्नाय सन्न्यस्य कर्मत्रैवर्गिकञ्च यत् वासुदेवे भगवति स्वात्मभावं दृढं गतः तदेव उच्यते। आप्तेः सर्वगुणानां य आत्मा आत्मा आत्मनामतया हरिम् उषास्ते नित्यशो विद्वान् आप्तकामस्तदा भवेत् इति वामनपुराणे उक्तम्। एतदुच्यते अत्र। संस्थां विघ्नाय सन्न्यस्य, हे राजन् इत्युक्त्वा हे मुनयः इति तत्र सूतपुराणिकाः वदन्ति। संस्थां विघ्नाय सन्न्यस्य कर्मत्रैवर्गिकञ्च यत्। संस्थां नाम मरणम् इत्यर्थः। सप्तमस्कन्द भागवतेऽपि अयं शब्दः तत्र प्रयुक्तो वर्तते। नारदः इन्द्रं प्रति वदति, त्वया न प्राप्यते संस्थाम् अनन्तानुचरो बली इति। यदा हिरण्यकशिपोः पत्नीं मारयितुं खड्गं स्वीकृतवान् इन्द्रः, तदानीं गर्भे प्रह्लादः वर्तते। तं मारयितुं भवान् न समर्थोसि इति त्वं न समर्थोसि इति साक्षात् नारदः इन्द्रं प्रति तदानीम् उक्तवान्, त्वया न प्राप्यते संस्थाम् अनन्तानुचरो बली इति। त्वया संस्थाम् अयं न प्राप्यते, अयं गर्भस्थः बालकः प्रह्लादः त्वया संस्थां न प्राप्यते, त्वं प्रह्लादं मारयितुं न शक्नोषि इति उक्तवान्। संस्था इत्यस्य मरणम् इत्यर्थः, मरणं मारणम् इत्यर्थः। यतः शदल्रुविशरणगत्यवसादनेषु इति धातुः, शदल्रु धातुः, अतः शदल्रुविशरणगति अवसादनम् इति कश्चन अर्थः वर्तते। अवसादनं नाम नाशनं मरणम् इत्यर्थः। अतः अत्रापि संस्थां विघ्नाय इति। मरणं विघ्नाय मरणं त्रैवर्गिकं
ಧರ್ಮ ಅರ್ಥ ಕಾಮ ಸಾಧನಂ ಯತ್ಕರ್ಮ ತತ್ಸನ್ಯಸ್ಯ ತ್ರೈವರ್ಗಿಕಂ ಕರ್ಮ ಮರಣಂ ವಿಜ್ಞಾಯ ಅವಶ್ಯಂ ಮಮ ಮರಣಂ ಭವಿಷ್ಯತ್ಯೇವ ಇತಿ ಜಾನನ್ ಅಯಂ ರಾಜ ತ್ರೈವರ್ಗಿಕಂಚ ಯತ್ ಕರ್ಮ ತತ್ಸನ್ಯಸ್ಯ ಧರ್ಮಾರ್ಥ ಕಾಮ ಸಾಧನಂ ಯತ್ ಕರ್ಮ ವರ್ತತೆ ತತ್ಸರ್ವಂ ಕರ್ಮ ತ್ಯಕ್ತ್ವಾ ಅತ್ರ ಆತ್ಮಭಾವಂ ಇತ್ಯೇತತ್ ಸ್ವಾತ್ಮತ್ವಂ ಇತ್ಯನ್ ಅನ್ಯಥಾ ಪ್ರತೀತಿವಾರಣಾಯ ಅತ್ರ ಆಚಾರ್ಯೈಃ ಪ್ರಮಾಣೇನೈವ ವ್ಯಾಚಷ್ಟೆ ಆಪ್ತೇಃ ಇತಿ ಯೋ ವಿದ್ವಾನ್ ಯಹ ವಿದ್ವಾನ್ ಯ ಆತ್ಮನಾಮತಯ ಹರಿಂ ಸರ್ವಗುಣಾನಾಂ ಯ ಆತ್ಮನಾಮತಯ ಹರಿಂ ಆಪ್ತೇಃ ಉಪಾಸ್ತೆ ನಿತ್ಯಶೋ ವಿದ್ವಾನ್ ಆಪ್ತಕಾಮಸ್ತದಾ ಭವೇತ್ ಇತಿ ವಾಮನೇ ಉಕ್ತಂ. ಅರ್ಥಾತ್ ಯಹ ವಿದ್ವಾನ್ ಹರಿಂ ಸರ್ವಗುಣಾನಾಂ ಆಪ್ತೇಃ ಹರಿಃ ವರ್ತತೆ ಶ್ರೀಕೃಷ್ಣಃ ವರ್ತತೆ ಶ್ರೀಕೃಷ್ಣಃ ಸರ್ವಗುಣ ಆಧಾರಃ ವರ್ತತೆ ಏವಂಚ ಸರ್ವಗುಣಾನಾಂ ಆಪ್ತೇಃ ಸರ್ವಗುಣ ಪೂರ್ಣತ್ವಾತ್ ತನ್ನಿಮಿತ್ತಾತ್ ಆತ್ಮನಾಮತೆಯ ಆತ್ಮಶಬ್ದವಾಚ್ಯತ್ವೇನ ನಿತ್ಯಶಃ ಯಹ ವಿದ್ವಾನ್ ತಮೇವ ಹರಿಂ ಉಪಾಸ್ತೆ ಉಪಾಸನಾಂ ಕುರುತೆ ಸಹ ತದಾಪ್ತಕಾಮಃ ಆತ್ಮಸ್ವರೂಪಭೂತ ಪರಮಾನಂದಃ ಭವೇತ್ ಸಹ ಪರಮಾನಂದಂ ಪ್ರಾಪ್ನೋತಿ ಇತಿ ಉಕ್ತಂ. ಆಪ್ತೇಃ ಸರ್ವಗುಣಾನಾಂ ಆಪ್ತೇಃ ಯಹ ಆತ್ಮನಾಮತಯ ಹರಿಂ ಉಪಾಸ್ತೆ ಸಹ ವಿದ್ವಾನ್ ನಿತ್ಯಶಃ ವಿದ್ವಾನ್ ಆಪ್ತಕಾಮಸ್ತದಾ ಭವೇತ್ ಸೋಪಿ ಆಪ್ತಕಾಮಃ ತದಾ ಭವತಿ ಇತಿ ವಾಮನಪುರಾಣೇ ಉಕ್ತಂ. ಸಂಸ್ಥಾಂ ವಿಜ್ಞಾಯ ಸನ್ಯಸ್ಯ ಕರ್ಮತ್ರೈವರ್ಗಿಕಂಚ ಯತ್ ವಾಸುದೇವೇ ಭಗವತಿ ಸ್ವಾತ್ಮಭಾವಂ ದೃಢಂಗತಃ ಇತ್ಯಸ್ಯ ಅಯಮರ್ಥಃ. ಭಗವತಿ ವಾಸುದೇವೇ ಸ್ವಾತ್ಮಭಾವಂ ದೃಢಂಗತಃ ಇತ್ಯಸ್ಯ ಅರ್ಥಃ ಕಃ? ಸ್ವಾತ್ಮಭಾವಂ ನಾಮ ಸ್ವೇನ ಸಾಕಂ ಅಭೇದಃ ಇತಿ ನಾರ್ಥಃ. ಕಿಂತು ಸಹ ಸರ್ವಗುಣಪರಿಪೂರ್ಣಃ ಇತಿ ಜ್ಞಾನಂ ಸಹ ಪ್ರಾಪ್ತವಾನ್. ಅನೇನ ಆತ್ಮಭಾವಂ ಗತ ಇತ್ಯೇತತ್ ಆವೃತ್ಯ ಯೋಜನೀಯಂ ಇತಿ ಸೂಚಯತಿ. ದೃಢಂ ಇತ್ಯಸ್ಯ ತಾತ್ಪರ್ಯಂ. ತತಶ್ಚ ಅಯಮರ್ಥಃ ವಾಸುದೇವೇ ಭಗವತಿ ವಿಷಯೇ ಆತ್ಮಭಾವಂ ಆತ್ಮ ಮಮ ಸ್ವಾಮಿ ಹರಿರ್ನಿತ್ಯಂ ಇತಿ ಭಾವನಾಂ ಗುಣಪೂರ್ಣಃ ಅಯಂ ಇತಿ ಗುಣಪೂರ್ಣತ್ವೇನ ಆತ್ಮಶಬ್ದವಾಚ್ಯತ್ವ ಉಪಾಸನಾಂ ದೃಢಂ ಯಥಾ ಸ್ಯಾತ್ ತಥಾ ನಿತ್ಯಶಃ ಪ್ರತಿದಿನಂ ಯಹ ಕರೋತಿ ಕುರ್ವನ್ ಆತ್ಮಭಾವಂ ಸ್ವಸ್ವಭಾವಭೂತಂ ಆನಂದಂ ಪ್ರಾಪ್ತಃ ಸನ್ ಪಪ್ರಚ್ಛ ಇತಿ ಅತ್ರ ಸಂಬಂಧಃ ಜ್ಞಾತವ್ಯಃ. ಹರಯೇ ನಮಃ. ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು. ಹರಯೇ ನಮಃ. ಹರಯೇ ನಮಃ. ಧನ್ಯವಾದ ಆಚಾರ್ಯ. ಹರಯೇ ನಮಃ. ಹರೇ ಕೃಷ್ಣ.